मयस्कराय च नमः शिवाय च शिवतराय च नमः देव्याय च पूज्याय च नमः मार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च नाद्याय च नमः षष्ट्याय च भेद्याय च नमः निकृत्याय च प्रभायाय च नमः हिरण्याय च प्रपत्याय च नमः विगुंशिलाय च शयनाय च नमः कपर्दिने च पुलस्तये च नमो कोशाय च गृह्याय च नमः कल्प्याय च गेयाय च नमः काव्याय च गौरहेशाय च नमो हृदयाय च निवेशाय च नमः वागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लौप्याय च नमः पूर्व्याय च सूर्याय च नमः वर्ण्याय च पर्णशद्याय च नमो अकुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमो अग्निर्गेभ्यो देवानागुं हृदयेभ्यो नमो विच्छेदकेभ्यो नमो विचिन्तकेभ्यो नमः निर्हतेभ्यो नमः विभक्तेभ्यः रामे अन्धसस्तमे दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मालोमो येषां किञ्चनामपत या ते रुद्रशिवा तनहु शिवा विश्वाहवेशजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने शयद्वीराय प्रवरामहे मतिं यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम्